श्रीमद्भगवद्गीतायाः पाठारम्भ। ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लाम्बरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्समं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविधये वसिष्ठाय नमो नमः। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः आभाललोचनः शम्भुर्भगवान् बादरायणः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। जतेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः प्रभवं न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। जुमामजमनादिं च वेत्ति लोकमहेश्वरम् असङ्मूढः समर्थेषु सर्वपापैः प्रमुच्यते। बुद्धि ज्ञान सम्मोह क्षमा सत्यं दमः समः। सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टि तपोदानं यशो यशः। भवन्ति भावभूतानां मत एव पृथग् विधाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मनसा जाता येषा लोक इमाः प्रजाः। एतं विभूतिं योगं च मम जो वेत्ति तत्त्वतः सुविकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मतः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा सावसमन्विताः। मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परं कथयन्तः समां नित्यं तृष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतं प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थ महमज्ञानजं तमः नाशयात्मात्मभावस्थो ज्ञानदीपेन भास्वता।
अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्वामृषयः सर्वे देवर्षि नारदस्तथा असीत देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदितं मन्ये जन्मं वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयमेवात्मनात्मानं वेत्थि त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमस्य शेषेण दिव्याह्यात्मविभूतयः जाभिर्विभूतिभिर्लोका निमां संवाप्यतिष्ठति कथं विद्यामहं योगिं स्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्ति शृणुतो नास्ति मे मृतं श्री भगवान वाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नश्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशय स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यनामहं विष्णु ज्योतिषं रविरं सुमान् मरीचि मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वितेशो यक्ष रक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोधसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मे कमाक्षरं यज्ञानं यपयज्ञोऽस्मि स्थावरणं हिमालयः अश्वत्थिः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः श्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां धराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक्
प्रजनश्चास्मि कंदर्प सर्पाणमस्मि वासुकिः अनन्तशास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादशास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽयं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्र भृतामहं शशानं मकरश्चास्मि स्रोतसमस्मि जाह्नवी सर्गाणामादिरन्तस्य मध्यं चैवहमार्जुन अध्यात्मविद्या विद्यानां बादः प्रवदतामहम् अक्षरामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरस्याः मुधवश्च भविष्यतं कीर्तिः श्रीवाक् च नारीणां श्रुतिर्मेधा धृतिः क्षमा गृहश्चाम तथा साम्नं गायत्री छन्दसामहं मासानां मार्गशिरोऽहं ऋतूनां कुसुमाकरः दीतं छलयतामस्मि तेजस्तेजस्विनामहं ययोस्मि व्यवसायोस्मि सत्त्वं सत्त्ववतामहं वृषीणां वासुदेवस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसनाः कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गृह्याणां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यच्चात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्धे सतः प्रोक्तो विभूते विस्तरो मया यद् यद् विभूतिमस्य तं श्रीमदुर्जितमेव वा ततदेवावगच्छत्वं मम तेजोंस संभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्यामिदं कृष्ण मेकंसेन स्थितो जगत् इति श्री महाभारते शतशास्त्र्यां सहितयं वैयासिक्यं भीष्म पर्वणि श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विभूति योगो नाम दशमोऽध्यायः भीमस्यापि रणे भंगो मुनेरपि
मति भ्रम यदि शुद्धमशुद्धं वा मम दोष न विद्यते। नमो ब्रह्मण देवाय गो ब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः। हरि ओम रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्री कृष्णार्पणमस्तु, श्री कृष्णार्पणमस्तु, श्री कृष्णार्पणमस्तु। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्।